नमः सर्वेभ्यः। अद्य मया सह वीणा महोदया अस्ति। सा ऑस्ट्रेलिया देशे वसति। इदानीमेव प्रारम्भकक्षां समापितवती। बहु सम्यक् संस्कृतेन वदति। इदानीं तया सह वार्तालापं करोमि। नमो नमः वीणा महोदये। नमांसि शुभा महोदय। नमांसि। कृपया स्वपरिचयं करोतु। मम नाम वीणा। अहं वस्तुतः मङ्गलूरुनगरात् अस्मि। इदानीं तु ऑस्ट्रेलिया देशे कैनबरा नगरे वसामि। अहं मानसिकस्वास्थ्य धात्री अस्मि। इदानीं वृद्धैः जनैः सह कार्यं करोमि। पूर्वं मस्तिष्क मेरुदण्ड च शल्यचिकित्सा विभागे कार्यं अकुर्वम्। बहु सम्यक्। बहु पुण्यं कार्यं करोति भवती। धात्री कार्यम् मम कृते तत् बहु पुण्यं कार्यं तत्। मम सौभाग्यम्। कथं भवती धात्री अस्ति, परन्तु कथं संस्कृतभाषायाम् आसक्तिः आगता भवत्यै? संस्कृत भाषायाः प्रति बाल्यात् आसक्तिः आसीत्। भारतीयसंस्कृतिं संस्कृतात् भेदं कर्तुं कोऽपि न शक्नोति। अस्माकं जीवने बहूनि संस्कृत पदानाम् उपयोगं कुर्मः। उदाहरणार्थं बहूनि भारतीय नामानि संस्कृते एव सन्ति। संस्कृतभाषा मधुरा भाषा, मह्यं बहु रोचते। मम संस्कृतभाषायाम् अभिरुचिं दृष्ट्वा मम परिवारः एषा प्रणालीम् उपायनं रूपेण दत्तवन्तः। यदा अहं मास्टर्स् इन् मेंटल् हेल्त् नर्सिंग् पठितवती, ऑस्ट्रेलिया देशे पठितवती, तदा अहं चिन्तितवती किमपि बहुमूल्यं पठितुम् इच्छामि। तदा अहं चिन्तितवती संस्कृतभाषां पठनीयम् इति। बहु सम्यक्। अनन्तरं भवती उक्तवती खलु, भवत्याः जन्मदिनार्थं भवत्याः पुत्राः पृष्टवन्तः किम् उपायनम् आवश्यं। तदा भवती उक्तवती संस्कृत प्रारम्भकक्षा एव उपायनरूपेण यच्छन्तु इति। आम् आम्। तद् बहु मम कृते हृदयस्पर्शी आसीत्। कापि जन्मदिनस्य उपायनार्थं प्रारम्भकक्षां पृच्छति इति ज्ञात्वा मम बहु आनन्दः अभवत्। अनन्तरं आसक्तिः आसीत् भवत्याः संस्कृतं शिक्षणीयमिति। कदा भवती इदानीं संस्कृतं शिक्षणीयमेव इति निश्चित्य आरम्भं कृतवती? अहं तु बहवः वर्षाः पूर्वात् यूट्यूब् मध्ये संस्कृतचित्राणि पश्यामि स्म। परन्तु पूर्ण अर्थं ज्ञातुं न शक्नोमि। संस्कृते एव पठितुम् इच्छामि। तदा अहं चिन्तितवती संस्कृत पठनीयम् इति। बहु सम्यक्। मम कक्षायाः विषये भवती कथं ज्ञातवती? भवत्याः कक्षायाः विषये अहं यूट्यूब् मध्ये संस्कृतचित्रैः ज्ञातवती। अहं भिन्न संस्कृत चित्राणि दृष्टवती।
तदा भवत्याः चित्राणि अपि दृष्टवती। भवती बहु सरलतया सुलभतया परन्तु बहु प्रभावेन पाठयति। भवत्याः संस्कृतभाषायाः प्रति आसक्तिः प्रेम भाषायाः प्रसरणार्थं भवत्याः अस्वार्थिं सेवा एतानि दृष्ट्वा मह्यं प्रेरणा दत्तवती। धन्यवादः। प्रारम्भकक्षायाः अनुभवः कथम् आसीत्? प्रारम्भकक्षायाः अनुभवः बहु सम्यक् आसीत्। मम पुत्री भरतनाट्यं पठति। भरतनाट्ये बहवः श्लोकान् च सन्ति। भिन्न भिन्न हस्तविनियोगः अपि सन्ति। इदानीं कक्षां समाप्य अहं बालेभ्यः अर्थं वक्तुं शक्नोमि। बालौ कर्णाटकसङ्गीतम् अपि पठतः। तत्र अपि संस्कृतस्य उपयोगः भवति। प्रारम्भ कक्षां समाप्य अहं किञ्चित् संस्कृते वक्तुं शक्नोमि। सरलश्लोकान् अवगन्तुं शक्नोमि। सरलगद्यं पठित्वा वक्तुं शक्नोमि। बहु सम्यक् आसीत्। प्रारम्भ भवती पाठ्यक्रमं सुसज्जितं स्थापयति स्थापितवती। कक्षायां चर्चा अपि बहु उपयोगः आसीत्। कक्षायाः अन्ते कथासमयः मह्यं बहु रोचते। बहु कथाः भवती उक्तवती इति मन्ये। अहं चिन्तयामि भवती अधिकाः कथाः उक्तवती कक्षायाम्। आम् आम्, अहं सर्वदा कथाः पठित्वा बहुवारं श्रुत्वा कण्ठस्थीकृतवती। कक्षायां साप्ताहिक पाठान् व्याकरणेन सह सम्बन्धः आसीत्। भाषायाः अभिवृद्धे व्याकरणम् अति अवश्यम्। प्रथमं व्याकरणं पठित्वा अनन्तरम् अभ्यासं गृहपाठं कृत्वा कथाः अहं कण्ठस्थीकृतवती। बहु सम्यक्। अनन्तरम् एकवारं भवती प्रारम्भकक्षायाः अन्तिममासे अहं प्रति सप्ताहम् एकं विषयं ददामि तद्विषये लिखितुं। तस्मिन् एकः विषयः आसीत् मम प्रियशिक्षकः इति। भवती भवत्याः कन्नडशिक्षकस्य विषये लिखितवती संस्कृते। बहु सम्यक् आसीत्। अनन्तरं तद् कक्षायां वयं चिन्तितवन्तः खलु, अन्ये छात्राः अपि उक्तवन्तः भवत्याः कन्नडशिक्षकः बहु सम्यक् कन्नडं पाठितवान्, तत्कारणात् भवत्यै संस्कृतशिक्षणं बहु सुलभम् अभवत्, अतः एव भवती बहु सम्यक् कक्षायाम् अपि बहु सम्यक् उक्तवती। अहं तत् भवतः कन्नडशिक्षकाय मम प्रणामं सूचयितुम् इच्छामि। अनन्तरम् अत्र कृपया तस्य विषये यद् लिखितवती तत् पठतु, बहु सम्यक् आसीत्। मम प्रियशिक्षकः श्री बाबुशेट्टी आसीत्। सः मह्यं प्रौढशालायां कन्नडभाषायाः अध्यापकः आसीत्। सः कन्नडभाषायाः व्याकरणे पारङ्गत आसीत्। सन्धि समास छान्दस च सरल आकर्षकरूपेण पाठितवान्। छात्रेषु भाषायाः प्रति कुतूहलं निर्मितवान्। तस्य व्यक्तित्वं बहु सरलः।
सः दयालु विनम्र च आसीत्। सः कदापि कुपितः न अभवत्। तेन भाषाया छात्रेषु संस्कृतिप्रेमं वर्धते स्म। सः मह्यं बहु प्रोत्साहं दत्तवान्, मम आत्मविश्वासं वर्धितवान् च। अहं दीर्घकालपर्यन्तं मम गुरवे पत्रं प्रेषयामि स्म। सः अपि प्रतिलेखं प्रेषयति स्म। न केवलं मह्यम्, अन्येभ्यः छात्रेभ्यः अपि तु सः शिक्षकः प्रेरणां दत्तवान्। बहु सम्यक्। तर्हि जीवने उत्तमशिक्षकस्य मूल्यं बहु अस्ति। महत्त्वं बहु अस्ति। निश्चयेन अस्ति। आम्। इदानीं बहवः संस्कृतं शिक्षितुम् इच्छन्ति, कक्षायामपि ते नामाङ्कनं कुर्वन्ति, परन्तु सर्वे अन्तपर्यन्तं न आगच्छन्ति। भवती अपि दृष्टवती स्यात्। इदानीं परन्तु भवती तु चिन्तयामि एकां कक्षामपि न त्यक्तवती, लैव् कक्षां न त्यक्तवती। सर्वासु कक्षासु भवती आसीत्। सर्वेषां जीवने विघ्नाः आगच्छन्ति एव, भवत्यै अपि आगताः स्युः, परन्तु कथं भवती तत् तीर्त्वा शिक्षणं समापितवती, प्रारम्भकक्षां समापितवती? कमपि उपायं सूचयितुम् इच्छति वा अन्येभ्यः? भवती उक्तवती बहवः जनाः छात्राः कक्षायां रेजिस्टर्ड् इति। यदि अस्मभ्यं संस्कृतभाषायाम् आसक्तिः कुतूहलम् अस्ति, तर्हि निश्चयेन प्रयत्नं करणीयम्। जीवनं तु व्यस्तम् अस्ति, परन्तु वयं किं विषयान् प्रति प्राधान्यता दद्मः, तान् विषयान् प्रति निश्चयेन वयं समयं व्यापयामः। मां तु अपि बहवः कार्याणि आसन्। अहमपि व्यस्तम् अस्मि, परन्तु संस्कृते मह्यं बहु आसक्तिः अस्ति। अहं कार्यानेन अपेक्षया लोकयानेन कार्यालयं गच्छामि। लोकयाने समयं प्राप्नोमि, संस्कृतं पठितुं श्रोतुं समयं प्राप्नोमि। अनन्तरं प्रतिदिनं भ्रमणार्थं गच्छामि, तदा अपि संस्कृतं शृणोमि, भवत्याः कक्षां शृणोमि। इव अहं संस्कृतम् अभ्यासम् अकुर्वम्। बहु सम्यक् उपायान् दत्तवती भवती। लोकयानेन गन्तुं शक्नुवन्ति चेत्, यदि लोकयानेन गच्छन्ति तर्हि तत्समये पठितुं शक्नुवन्ति। अनन्तरं निश्चयेन सर्वे भ्रमणार्थं गच्छन्ति आरोग्यार्थं, तत्समये संस्कृतपाठान् श्रुत्वा तथा समयं कर्तुं शक्नुवन्ति। बहु उत्तमः उपायः। अन्येपि तस्य उपायस्य उपयोगं कर्तुं शक्नुवन्ति। यदि वयं बहुवारं शृण्मः, तदा पठितुं शक्नुमः। कश्चित् कारणात् मध्ये स्थगयामः चेत् पुनः प्रारम्भं कर्तुं किञ्चित् कष्टं भवति। व्याकरणं तु अवश्येन पठनीयं। गृहपाठम् अभ्यासं च कुर्वन्ति चेत् भाषा किञ्चित् कालानन्तरं भाषा सुलभतया आगच्छति। सत्यं। कियत् कालं भवती पठनार्थं व्ययितवती प्रतिदिनं अथवा प्रतिसप्ताहं? प्रतिदिनं
एतावत् समयं न स्थापितवती। यदा समयं प्राप्नोमि तदा अहम् अभ्यासम् अकुर्वम् कुर्वम्। परन्तु शुक्रवासरे सायङ्काले शनिवासरे प्रातःकाले अभ्यासं तु निश्चयेन करोमि। गृहपाठं विना लुप्तम् अकुर्वम्। बहु सम्यक् आसन् भवत्याः वाक्यानि कक्षा। अहम् आनन्दम् अनुभूतवती श्रुत्वा। अनन्तरं कतिवारं पाठान् शृणोति स्म भवती? यदा अहं पाकशालायां पचामि तदा लौड् स्पीकर् मध्ये शृणोमि। अथवा एर्बड् थ्रू शृणोमि। कथाः कण्ठस्थी कृत्वा बालाभ्यां प्रथमं संस्कृते एव कथयामि, अनन्तरं कन्नड भाषायाम् अनुवादः कृत्वा कथयामि स्म। मम बालौ अपि कानिचित् संस्कृतपदानि जानीतः इदानीम्। उत्तमम्। भवती यदा संस्कृतेन कथां वदति स्म ते अवगन्तुं शक्नुवन्ति स्म वा? तौ अवगन्तुं शक्नुतः वा? न, सर्वम् अवगन्तुं न शक्नुतः। कानिचित् पदानि आगच्छामि, गच्छामि, कदा, कुत्र, खादामि, पिबामि। उत्तमं। भवती इदानीं बीजं स्थापितवती, अग्रे कदाचित् तेषु आसक्तिः आगच्छति संस्कृतं पठनीयम् इति। बालौ संस्कृते एव प्रार्थनां कुरुतः, श्लोकान् वदतः। हिन्दू स्वयंसेवक सङ्घः अस्ति अत्र। वयं शनिवासरे हिन्दू स्वयंसेवक सङ्घार्थं मिलामः। तत्र अपि सङ्घगीतं, डिफ्रेण्ट् थिङ्ग्स्, भिन्न भिन्न विषयाः संस्कृते एव सन्ति। बहु सम्यक्। ते तर्हि बहु संस्कृतं शृणुतः तौ? आम् आम्। बहु सम्यक्। अन्ते भवती अन्यत् किमपि वक्तुम् इच्छति वा? आम्, भारतीयसंस्कृतिः संस्कृतभाषायाम् एव अस्ति इति मम अभिप्रायः। यदि वयं भारतीयसंस्कृतिं रक्षितुम् इच्छामः तर्हि संस्कृत भाषां निश्चयेन पठनीयम्। एतत् अत्यमूल्यदायं। वयं अस्माकं अग्रिम वंशश्रेणीं दातुं शक्नुमः। आम्, सम्पत्ति, संस्कृतभाषा सम्पत्तिं दातुं शक्नुमः। आम्, बहु सम्यक्। मम तु सौभाग्यमेव भवती इव छात्रां प्राप्तुं। मम बहु प्रिया छात्रा अस्ति भवती। सौभाग्यं तु मम एव अस्ति। शुभ महोदय। ममापि बहु आनन्दः। मम तु भवत्याः कक्षायां भवत्याः वाक्यानि श्रुत्वा, भवत्याः प्रश्नान् श्रुत्वा मम बहु आनन्दः। अनन्तरं भवत्याः श्रद्धां दृष्ट्वा अपि मम बहु आनन्दः अभवत्। बहु धन्यवादाः वीणा महोदये, समयं स्वीकृत्य अद्य छात्रालापम् अपि कृतवती। बहु धन्यवादः। धन्यवादः।